ओम श्री गणेशाय नमः। ओम नमो भगवते वासुदेवाय। श्रीमद् भागवत महापुराण प्रथम स्कंध प्रथम अध्याय। सुतंको शौनकादि ऋषिमानंकर प्रश्न मंगलाचरण। जन्मादस्य जतो वर्णयादितरत स्विज्ञस्वराट् तेने ब्रह्महृदाजवादिकवये मुह्यन्ति यत्सूरयः तेजो वारी मृदां तथा विनिमयो यत्र त्रिसर्गमृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मः प्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तुशिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र पृथिवी शुश्रूषितत्सत्फलात्। निगमो कल्पतरुर्गलितं फलं सुखमुखादमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। नैमिषे निमिषक्षेत्रे ऋषयः शौनकादयः सत्रं स्वर्गाय लोकाय सहस्रशममासत। तो एकदा तु मुनयः प्रातरहूताग्नयः सत्कृतं सुतमासीनं पप्रच्छुरिदमारदात्। ऋषयोऽचुः त्वया खलु पुराणानि सेतिहासानि च नव अख्यातान्यप्रधीतानि धर्मशास्त्राणि जान्युत। जानी वेदविदां श्रेष्ठो भगवान् बादरायण अन्ये च मुनयः श्रुत परावरो विदुः। वेत्सत्वं सौम्य तत्सर्पं तत्तत् सदनुग्रहात् ब्रूयुः स्निग्धस्य शिष्यस्य गुरवो गुह्यं कुत। तत्राज्ञशास्त्रुष्मन् भवता यद्विनिश्चितं पुंसामेकं ततः श्रेयस्तनः संसितुर्मर्हसि। प्रायेणाल्पायुषः सभ्य कलावस्मिन् युगे जनाः मन्दा सुमन्दमतयो मन्दभाग्या ह्युपद्रुताः। भूरिणि भूरि कर्माणि श्रोतव्यानि विभागशः अतः साधुत्र यत्सारं संवृद्धत्य मनीषया। गृहीण श्रद्धधानानां येनात्मा सम्प्रसीदति। श्रुत जानासि भद्रं ते भगवान् सत्ततां पति। देवज्ञां वसुदेवस्य जातोजस्य चिकीर्षया तन्न शुश्रूषमाणार्हर्म संज्ञानुवर्णितं यस्यावतारभूतानां क्षमाय च भवाय च। आपन्न संस्कृतिं घोरां जन्नाम विवशो गृणन् ततः सद्यो विमुच्येत यद्बिभेति स्वयं भयम्। यत्पादसंश्रयः श्रुत मुनयः प्रशमायना सद्य पुनस्तुपस्पृष्ट्वा सुधुन्यापो अनुसेवया। को वा भगवतस्तस्य पुण्यश्लोकेऽद्ययकर्मणः शुद्धिकामो न शृणुयात् जसः कलेमलापम्। तस्य कर्माण्युदाराणि परिगीतानि सूरिभिः ब्रूहिणः श्रद्धधानानां लया दशतः फला। अध्याख्या हि हरेर्धीमम् अवतार कथा लीला विदधतः वैरम् ईश्वराश्रित्य मायया।
वयं तु न वितृप्याम उत्तमश्लोकविक्रमे यशृणुत्वां रसज्ञानं स्वादु स्वादु पदे पदे कृतवान् किल विद्याणि सह रामेण केशव अतिमर्त्यानि भगवान् गूढः कपटमानसः कलिमागतम् अज्ञाय क्षेत्रेऽस्मिन् वैष्णवे वयम् आसीना दीर्घसत्रेण कथायां सख्यणा हरेः त्वं नः सन्दर्शितो धात्रा दुस्तरं निश्चितार्षितं कलिं सत्त्वहरं पुंसां कर्णधारैवार्णवम् ब्रूहि योगेश्वरे कृष्णे ब्रह्मण्ये धर्मबर्मणि स्वां काष्ठामधुनोपेते धर्मः कं शरणं गतः धर्म कं शरणं गतः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नमिषयोपाख्याने प्रथमोऽध्यायः भीमस्यापि रणे भङ्गो मुनेऽपि मतिभ्रमं यदि शुद्धम् अशुद्धं वा मम दोषो न विद्यते।